श्रीत्रिनाथाष्टोत्तरशतनामावली प्रारम्भः। ॐ भूतात्मनाय नमः। ॐ अव्ययाय नमः। ॐ पुरुषाय नमः। ॐ परमात्मने नमः। ॐ बलाय नमः। ॐ भूतकृते नमः। ॐ सर्वाय नमः। ॐ मुकुन्दाय नमः। ॐ अमेयात्मने नमः। ॐ शुभप्रदाय नमः। ॐ कृतये नमः। ॐ पावनासाय नमः। ॐ तेजसे नमः। ॐ गणपतये नमः। ॐ योगाय नमः। ॐ दीर्घाय नमः। ॐ सुदीर्घाय नमः। ॐ अविघ्नाय नमः। ॐ प्राणदाय नमः। ॐ मधुने नमः। ॐ पुनर्वसवे नमः। ॐ माधवाय नमः। ॐ महादेवाय नमः। ॐ सिद्धये नमः। ॐ श्रीबलाय नमः। ॐ नवनायकाय नमः। ॐ हंसाय नमः। ॐ बलिने नमः। ॐ भवाय नमः। ॐ आनन्ददाय नमः। ॐ गुरवे नमः। ॐ आगमाय नमः। ॐ अनलाय नमः। ॐ बुद्धये नमः। ॐ पद्मनाभाय नमः। ॐ सुफलाय नमः। ॐ ज्ञानदाय नमः। ॐ ज्ञानिने नमः। ॐ शशिबिन्दवे नमः। ॐ पवनाय नमः। ॐ खगाय नमः। ॐ सर्वव्यापिने नमः। ॐ रामाय नमः। ॐ निधये नमः। ॐ सूर्याय नमः। ॐ धन्विने नमः। ॐ अनादनिधनाय नमः। ॐ पवित्राय नमः। ॐ अणिम्पे नमः। ॐ परमेश्वराय नमः। ॐ विक्रमाय नमः। ॐ कान्ताय नमः। ॐ महेशाय नमः। ॐ देवाय नमः। ॐ अनन्ताय नमः। ॐ मृदवे नमः। ॐ अक्षयाय नमः। ॐ ताराय नमः। ॐ हंसाय नमः। ॐ वीराय नमः। ॐ आदिदेवाय नमः। ॐ सुलभाय नमः। ॐ तारकाय नमः। ॐ भाग्यदाय नमः। ॐ अधाराय नमः। ॐ सूराय नमः। ॐ शौर्याय नमः। ॐ अनिलाय नमः। ॐ संभवे नमः। ॐ सुकृतिवे नमः। ॐ तपसे नमः। ॐ भीमाय नमः। ॐ गदाय नमः। ॐ कपिलाय नमः। ॐ लोहिताय नमः। ॐ समाय नमः। ॐ अजाय नमः। ॐ वसवे नमः। ॐ विषमाय नमः। ॐ मायारूपाय नमः। ॐ कपये नमः। ॐ वेदाङ्गाय नमः। ॐ नामनाय नमः। ॐ विश्वतेजसे नमः। ॐ वेद्याय नमः। ॐ संहराय नमः। ॐ दमनाय नमः। ॐ दुष्टध्वङ्काय नमः। ॐ बन्धकाय नमः। ॐ अजाय नमः। ॐ अजिताय नमः। ॐ ईशानाय नमः। ॐ बलवते नमः। ॐ महादेवाय नमः। ॐ सुखदाय नमः। ॐ परात्पराय नमः। ॐ क्रूरनाशिने नमः। ॐ भोगाय नमः। ॐ शुभसन्दाय नमः। ॐ पराक्रमाय नमः। ॐ सतीशाय नमः। ॐ सत्सलाय नमः। ॐ देवदेवाय नमः। ॐ वासुदेवाय नमः। ॐ ब्रह्मणे नमः। ॐ विष्णवे नमः। ॐ महेश्वराय नमः। ॐ त्रिमूर्तिस्वरूप श्री त्रिनाथदेवा।